వరుణ భగవానికి ఓం వసోర్ధారా జ్యోతిర్మేధారాధతిదేవాయేషూయతే ఘృతస్య వా ఏన మే చాధారా ముష్మిల్లోకే పిన్వమానోపతిష్ఠత ఆజ్యేన జుహోతి తేజో వా ఆజ్యంతే తేజో వసోర్ధారా తేజసైవ స్మై తేజో వరుంధే లోకమమవై వసోర్ధారా కామానేవావరుంధే శంచ మే మయశ్చ మే ప్రియంచ మే ను కామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వస్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణంచ మే జంతా చ మే ధర్తా చ మే क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे दीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सिदिरञ्च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे द्वाविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चापिजश्च क्रतुस्तसुवस्तमूर्धा जव्यश्च यस्ताञ्जायनस्ताञ्जस्त भुवनस्त भुवनस्ताधिपतिस्त स्वाहा पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति पूर्णाहुतिमुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता बलसिद्धिरस्तु अदितेन्वमग्गुस्थाः अनुमतेन्वमग्गुस्थाः सरस्वतेन्वमग्गुस्थाः देवसवितः प्राचावीः ओमान्ते यज्ञेश्वराय नमः लमृथिवी तत्त्वात्मने प्रणीता स्वप आनीय पूर्णपात्रमादाय पुनः पूरयित्वा सदसीत्यभिमन्त्र्य ओम सदसि तन्मे भूया सर्वमति सर्वं मे भूया पूर्णमति पूर्णं मे भूया अक्षितमति मामे क्षेष्ठाः येन देवा पवित्रेण आत्मानं पुनते तेन सहस्रधारेण पावमान्यः पुनन्दु मा प्राजापत्यं पवित्रमो शतोद्यामगं हिरण्मयमो तेन ब्रह्मविदो वयम् भूतं ब्रह्म गुणीमहे इन्द्रस्सुनीते तहमा पुनातो सोमस्वस्या वरुणः समीच्या यमो राजा प्रमृणाभिपुनादमा जातवेदामोर्जयन्ते यज्ञेश्वराय नमः लं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि नमः स्वाहा पुष्पं परिकल्पयामि नमः स्वाहा यं वायुतत्त्वात्मने धूपं परिकल्पयामि नमः स्वाहा यं वायुस्तत्त्वात्मने धूपं परिकल्पयामि नमः स्वाहा वं अमृततत्त्वात्मने अमृतोपहार नैवेद्यम् ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम सर्वतत्त्वात्मने ताम्बूलादि सर्वोपचार पूजा समर्पयामि नमः स्वाहा अथ प्रदक्षिणम् ओम स्वस्ति स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं तेज आयुष्यं आरोग्यं देहि मे हव्यवाहन देहि मे हव्यवाहन ओम नमः इति बाजा ప్రదక్షిణ చేయాల్సి ఉంటుంది మిగతా అందరూ కూర్చోండి వారు మాత్రమే తిరుగుతారు దయచేసి వేరే భావించవద్దు
अस्मान् विश्वानि देव भजुनानि विद्वान् योऽध्यस्मज्जुहुरानमेनो भूजिष्ठान्ते नम उक्तिं विधेम सकृत्ते अग्ने नमः द्विस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः दशकृत्वस्ते नमः शतकृत्वस्ते नमः आसहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्ते अस्तु मामाहि गोचेः नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नमः आहवनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेयाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्त केशव कृष्ण विष्णो हृषीकेश वासुदेव नमोऽस्तु ते अनेन यस्य स्मृत्या च नामोक्त्या तव पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे हुताशनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्युदन्तु मया देव परिपूर्णं तदस्तु ते अनेन पूर्वसङ्कल्प बाजा पालंడి बाजा अनेन पूर्वसङ्कल्पानुसारेण कृता नदी वापी कूप तटाकादिषु अपां पूर्णता सिद्ध्यर्थं सुवृष्टिप्राप्त्यर्थं तथा च वरुणयागाक्षे शुभकर्मणि रक्षाबन्धन पंचगव्यप्राशन अंकुरारोपण ऋत्विक्वरणपूर्वक अखंड दीपाराधनेन षोडशस्तंभ पूजनेन योगिनी मंडप वास्तु मंडप नवग्रह मंडप सर्वतो भद्र मंडल पूर्वक कलशस्थापन पूर्वक समिष्टि पूजनेन महान्यास पूर्वक शतरुद्राभिषेचनेन लक्ष बिल्वार्चनेन ऋष्यशृंग मृण्मय विग्रह स्थापन पूर्वक लक्ष वरुण जप लक्ष ऋष्यशृंग जप तर्पण पूर्वक चतुर्वेद वारुणानुवाक पूर्वक विराट पर्व पारायण विराट पर्व प्रवचन इंद्राक्षी स्तोत्र पारायण संपुटी विधानेन